श्री गुरुभ्यो नमः हरि ओम नेत्राज्ञा गिरिराज स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरसनाय नमः वासुदेवाय नमः प्रसन्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः लोकिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तो वधूसाक्षाः ये ते कुम्भालकाः ये तेषां वर्धनं ब्रह्मकर्मा समारभेत् ओम मोह ओम भुवः ओम स्वः ओम महः ओम जनः ओम दवः ओम सत्यं श्री भगवताग्नेय सवने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरागते श्वेतवराहकल्पे वैवस्वतंतरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन श्रीप्रवणां संवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुण विदेशनुदिष्टायामस्यां श्रीमानस्य गोत्रस्नाम्नस्य गौतमसगोत्रस्य गोपालस्य सत्यवतीनाम्नस्य जामिनीनाम्नस्य जामिनीनां कुटुम्बानां गौतमसगोत्रस्य मणिरामाचार्युनां च लक्ष्मणसमानं कुटुम्बानां गौतमसगोत्रस्य कृष्णमाचार्युनां च सूर्यमणिनाम्नस्य ऐश्वर्याणां च हेमन्तां कुटुम्बानां ब्रह्मऋषिवर्गस्य मर्दिनाम्नस्य कल्याणिनाम्नस्य अक्षितलक्ष्मणरचिकानन्दः कुटुम्बनसनाथगोत्रस्य अशोकचार्यनाम्नस्य लक्ष्मीसन्तोषकुमारनाम्नस्य नवज्योतिनाम्नस्य कार्तिकेयनाम्नस्य भानुप्रियनाम्नस्य स्वाधीनां कुटुम्बानां उपनीलगोत्रस्य अशोकयादवनाम्नस्य रूपालिनाम्नस्य कौशिकनाम्नस्य सूरल्यादवनां सहकुटुम्बानां सुवर्णसगोत्रस्य चन्द्रमूर्तिनाम्नस्य वैशालीनाम्नस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारेड्डनाम्नस्य श्रीदेवीनाम्नस्य सायमनस्यनाम्नस्य सायमनोजनाम्नस्य सहकुटुम्बानां सुरसारगोत्रस्य नारायणनाम्नस्य अन्नभूतानाम्नस्य विजयान्दनाम्नस्य कृष्णादयानन्द सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डन्यस्य उमानाम्नस्य साईवर्गमरेड्डन् सहकुटुम्बानां यज्ञगोत्रस्य इलिकनोल्लगोत्रस्य शरच्चन्द्ररेड्डन्यस्य सुप्रियानन्दस्य दीकानन्दस्य भगवान् रेड्डन्यस्य शोभानन्द सहकुटुम्बानां खुर्द्रोणगोत्रस्य हर्षवर्धनरेड्डन्यस्य मनीषानन्दस्य नरसिंहरेड्डन्यस्य हिन्दुमध्यनामधेयस्य सहकुटुम्बानां संख्यागोत्रस्य श्रीशरणनाम्नस्य विजयलक्ष्मणाम्नस्य श्रीकान्तनाम्नस्य अनोषानाम्नस्य कन्निकानाम्नस्य श्रीनाथनाम्नस्य ध्रुवञ्जनाम्नस्य सहस्राम्नस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनाम्नस्य सोनीनाम्नस्य विकासनाम्नस्य अभिषेकनाम्नस्य सहकुटुम्बानां चरकनोल्लगोत्रस्य महेबलरेड्डनाम्नस्य मंजुलानाम्नस्य यशवन्तरेड्डनाम्नस्य कवितानाम्नस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचार्यनाम्नस्य सुजातानाम्नस्य कृष्णानाम्नस्य बालाजीवेङ्कटनाम्नस्य सहकुटुम्बानां धावण्डगोत्रस्य वेङ्कटरमणानाम्नस्य लक्ष्मीनाम्नस्य सहकुटुम्बानां
भगवानस्य गोत्रस्य वंशीकृष्णानन्दस्य हिमजानन्दस्य सह कुटुम्बानां वैत्रति महर्षिवर्गस्य विजयकुमारनन्दस्य कल्याणीनन्दस्य कृष्णवर्णिकानन्दस्य युवनसूर्यानन्दस्य सह कुटुम्बानां विरजगोत्रस्य विकासनन्दस्य भवानीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सह कुटुम्बानां अक्षत्रगोत्रस्य भानुशङ्करनारायणनन्दस्य अनेकानारायणनन्दस्य रव्यानन्दनारायणनन्दस्य अनेकानारायणनन्दस्य सह कुटुम्बानां युगलपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवानन्दस्य सह कुटुम्बानां पिपर्लगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मौलिकानन्दस्य ज्ञानचैतन्यानन्दस्य वेङ्कटरावनन्दस्य श्यामलानन्दस्य सह कुटुम्बानां क्षणकुलगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मनेश्वरनन्दस्य सात्विकनन्दस्य मन्विकनन्दस्य मनम्मानन्दस्य सह कुटुम्बानां बैडिपालगोत्रस्य बाबुरानन्दस्य शिवकुमारनन्दस्य कृष्णकिरणनन्दस्य विनय कार्तिकनन्दस्य दीप्तिमारिनन्दस्य कियानन्दस्य रोहितानन्दस्य सह कुटुम्बानां पशुपतिगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य सहर्षनन्दस्य लक्ष्मीनन्दस्य सह कुटुम्बानां यालकुलगोत्रस्य मोहन रेड्डिनन्दस्य वाणीनन्दस्य ऋषिकेशनन्दस्य सह कुटुम्बानां चक्नोर्गोत्रस्य वेणुगोपालरेड्डिनन्दस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डिनन्दस्य हरिवर्धनरेड्डी सह कुटुम्बानां पशुपतिगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरसेनन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणनन्दस्य सह कुटुम्बानां भारतगोत्रस्य फणिरानन्दस्य शेषुनन्दस्य वेङ्कटश्रीकान्तनन्दस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगौडनन्दस्य सतीशगौडनन्दस्य वरदानन्दस्य आदित्यगौडनन्दस्य ऋतिकानन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्दस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य श्राव्यानन्द सह कुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौडनन्दस्य स्वरूपिणीनन्दस्य साहित्यविजयगौडनन्दस्य सङ्गीतानन्दस्य सह कुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनीनन्दस्य सह कुटुम्बानां रामानुजगोत्रस्य सन्दीपनन्दस्य श्रावणीनन्दस्य श्रेयांसानन्दस्य सह कुटुम्बानां भास्वन्तब्रह्मर्षिगोत्रस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य आकाङ्क्षानन्दस्य सह कुटुम्बानां रविकुलगोत्रस्य चन्द्रमौलीनन्दस्य बहुलादेवीनन्दस्य पृथ्वीनन्दस्य पुष्पानन्दस्य निर्वेनन्दस्य सह कुटुम्बानां यजनकुलगोत्रस्य ईश्वररावनन्दस्य सत्यवतीनन्दस्य लोकेशानन्दस्य नन्दितानन्दस्य गुरुशरणनन्दस्य धीरानन्दस्य ईश्वरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य
निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य ऋतुनन्दस्य नितिश्रीनन्दस्य सहकुटुम्बानामात्रेयगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋत्विक्नन्दस्य साईरक्षितानन्दस्य सहकुटुम्बानां पुण्यगोत्रस्य शिवशङ्करनन्दस्य जोष्णानन्दस्य साईष्ठानन्दस्य अभिनवनन्दस्य सहकुटुम्बानां जीलकरगोत्रस्य ओवनकुमारनन्दस्य पद्मावतिकरण्मनन्दस्य सान्वीनन्दस्य सहकुटुम्बानां वशिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य इप्सितानन्दस्य जयरावणं सहकुटुम्बानां दक्षिणमहामनगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य बाणतेजनन्दस्य मिहिरानन्दस्य गौतमनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतरामनन्दस्य सुवर्णानन्दस्य संहितानन्दस्य चरितानन्दस्य सहकुटुम्बानां वार्तुलसगोत्रस्य साम्बशिवदीपकनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभाजयानन्द सहकुटुम्बानां वैदिकसमाजगोत्रस्य साईदेवनन्दस्य श्रावणनन्दस्य श्रीहानन्द सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहन रावनन्दस्य रेणुकानन्दस्य साईप्रीक्षानन्दस्य प्रीतिनन्द सहकुटुम्बानां चंद्रकुलगोत्रस्य संतोषकुमारनन्दस्य रजयितानन्दस्य वेङ्कटम्मानन्दस्य सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामाचरणस्य माधवनन्दस्य सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनन्दस्य रामानन्दं सहकुटुम्बानां रामानन्दं सहकुटुम्बानाम् आत्रेयगोत्रस्य एयमंसिनन्दस्य लक्ष्मीदिव्यानन्दस्य लक्ष्मीप्रख्यानन्दस्य सहकुटुम्बानां निगुडगोत्रस्य रवीन्द्रनाथनन्दस्य सुभाषिणन्दस्य निहारिकारेड्डनन्दस्य कार्तिकरेड्डनन्दस्य रामसुब्बारेड्डनन्दस्य नागलक्ष्मीनन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मनोजनन्दस्य विशानन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य रवीन्द्रकुमारनन्दस्य उमानन्दस्य विनायकनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तनन्दस्य महेश्वरनन्दस्य अक्षितनन्दस्य आरुष्टं सहकुटुम्बानां सोलोलगोत्रस्य विश्वनाथप्रतापयादवनन्दस्य सदनानन्दस्य श्रेयानन्दस्य यदीक्षायादवनं सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारनन्दस्य शारदानन्दस्य हरेष्टानन्दस्य विक्टोरियानन्दस्य दियानन्दस्य स्निग्धानन्द सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानन्दस्य मंजुलानन्दस्य नीरजानन्दस्य तेजस्वीनन्दस्य मेधस्वीनन्दस्य देवांशानन्दस्य सहकुटुम्बानां बडगरगोत्रस्य सत्यवतीदेवीनन्दस्य फणिकुमारनन्दस्य श्रीगौरीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पार्थसारथनन्दस्य उमेशवर्धनन्दस्य श्रीरामनन्द सहकुटुम्बानां सुगर्लगोत्रस्य दयानन्दनन्दस्य वरलक्ष्मीनन्दस्य वाणीचन्दनन्दस्य नागराजनन्दं सहकुटुम्बानां कोलमारगोत्रस्य रोशनन्दस्य इन्दुनन्दस्य अक्षितानन्दस्य निष्ठानन्दस्य सहकुटुम्बानां कन्नकुलगोत्रस्य साईकर्णन्दस्य प्रतिभानन्दस्य षण्मुखनन्दनं सहकुटुम्बानां पूजलगोत्रस्य नरसिंहानन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरनन्दस्य लतानन्द सहकुटुम्बानां पूजलगोत्रस्य गीताश्रीनन्दस्य राजूनन्दस्य चन्द्रहासनन्दस्य पुनर्नवीनन्दस्य सहकुटुम्बानां भारतगोत्रस्य हसनबालनन्दस्य संध्यारविनन्दस्य ऐश्वर्यानन्दस्य
हर्षितानन्दस्य कार्तिकेयराजस्य कुटुम्बानां जमदग्निपुत्रस्य शङ्कररावणस्य शोभारानन्दस्य शिवकुमारानन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशानन्दस्य श्रीयानन्दः कुटुम्बानां कौण्डिन्यपुत्रस्य जयरामानन्दस्य राणीनन्दस्य अरुणकुमारानन्दस्य निकितानन्दस्य हर्षवर्धनानन्दस्य सहकुटुम्बानां चन्द्रपार्वतस्य हरिप्रसादरेड्डस्य ज्योतिनन्दस्य जितेन्द्रप्रसादरेड्डस्य कुटुम्बानां परशुरामभद्रस्य जयकुमारानन्दस्य रथदेवानन्दस्य आरुद्रानन्दस्य आर्यानन्दः कुटुम्बानां कौण्डिन्यपुत्रस्य वासुगौरनन्दस्य काव्यानन्दस्य प्रणवीनन्दस्य श्रीलक्ष्मीनन्दः कुटुम्बानां आरुट्लपुत्रस्य हनुमन्तरावनन्दस्य लक्ष्मीनन्दस्य पार्थनन्दस्य स्वातिनन्दस्य रुक्मिणीनन्दस्य आदित्यानन्दः कुटुम्बं सनातनपुत्रस्य रघुचार्यनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य चन्द्रचार्यनन्दस्य सहकुटुम्बानां सनातनपुत्रस्य लोकश्रेणस्य अरुणनन्दस्य पिङ्गलानन्दस्य जयमानन्दस्य सहकुटुम्बानां पुनर्नलभद्रस्य कोटीश्वररावनन्दस्य शेषकुमारानन्दस्य वेङ्कटशयनन्दस्य हर्षितानन्दस्य सहकुटुम्बानां गार्गीगोत्रस्य सन्ध्यारानन्दस्य रविनन्दस्य भास्करनन्दस्य सहकुटुम्बानां पालकैगोत्रस्य सोमयानन्दस्य रूपादेवीनन्दस्य शरण्यानन्दस्य लितीशानन्दस्य लिनेशानन्दस्य सहकुटुम्बानां शिवगोत्रस्य साईकरनन्दस्य हेमनाथनन्दस्य शैलजानन्दस्य पद्मानन्दस्य सहकुटुम्बानां मुद्रुपालगोत्रस्य सुधाकररेड्डिनन्दस्य पुनर्नलभद्रस्य कोटेश्वरानन्दस्य शेषकुमारानन्दस्य वेङ्कटसायिनन्दस्य हर्षितानन्दस्य सहकुटुम्बानां गार्गेयगोत्रस्य सञ्जयरानन्दस्य रविनन्दस्य भास्करनन्दस्य सहकुटुम्बानां पालकैगोत्रस्य सोमयानन्दस्य रूपदेवानन्दस्य शरण्यनन्दस्य विद्येशनेशनन्दः शिवगोत्रस्य साईकरनन्दस्य हेमवर्धनं शैलजानन्दस्य पद्मानन्दः कुटुम्बानां मधुरपालगोत्रस्य सुधाकरनन्दस्य सरोजनन्दस्य विजयकृष्णनन्दस्य हरिदिव्यानन्दस्य सदादेवीनन्दस्य मयूखानन्दः कुटुम्बानां टंगुटूरुगोत्रस्य वरुणकुमाररेड्डस्य पुष्पानन्दस्य अन्यानन्दस्य मदनमोहनरेड्डस्य भूलक्ष्मीदेवनन्दस्य सहकुटुम्बानां कौण्डिन्यपुत्रस्य धनचक्रगौण्डस्य राजेश्वरनन्दस्य हर्षवर्धनगौण्डं सहकुटुम्बानां सनातनपुत्रस्य प्रभाकर सिद्धार्थनन्दस्य प्रियदर्शनन्दस्य शोभारानन्दस्य सहकुटुम्बानां मधुरामपुत्रस्य रामगोपालरेड्डस्य श्रावणीनन्दस्य गोवर्धनरेड्डस्य विजयलक्ष्मणं सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य वाणिश्रीनन्दस्य विनीतनन्दस्य प्रत्यक्षनं सहकुटुम्बानां कमलागोत्रस्य अच्युतरेड्डस्य पद्मानन्दस्य राजेश्वरीनन्दस्य नम्रतानं सहकुटुम्बानां प्रतिपालगोत्रस्य रविशङ्करनन्दस्य रजनीनन्दस्य उमामहेश्वरनन्दस्य विजयलक्ष्मणं सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथरवीन्द्रनन्दस्य निर्मलानन्दस्य अभिजितं सहकुटुम्बानां भारतगोत्रस्य मधुनारायणनन्दस्य निखिलानन्दं सहकुटुम्बानां कासरगोत्रस्य रमादेवीनन्दस्य मनोदनं सूर्यनन्दं सहकुटुम्बानां
कौंडिन्यगोत्रस्य श्रीहरिहर भास्कर पद्मराजस्य मीनाक्षी देवानन्दस्य तेजस्वनं जयकुमार टंगुटुलवर्गस्य संतोषरेड्डिनन्दस्य वैशेश्वरेड्डिनन्दस्य हंसने नन्दस्य रजतरेड्डिनं जयकुमारं हंसने रजतरेड्डिनन्दस्य वैशेश्वरेड्डिनन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य वासिन्वानं सैलं देवं दक्षिणं दारुणं दहकुटुम्बानां मुनिगोत्रस्य वीरप्रवीणेटान्यस्य चैतन्यानन्दस्य आरोष्टान्यस्य निर्वाणं दहकुटुम्बानां चौगोत्रस्य संदलकुमारनन्दस्य स्टेल्लानन्दस्य सूर्यकुमारनन्दस्य कार्तिकेयनन्दस्य सहकुटुम्बानां नागेन्द्र महर्षिगोत्रस्य रंजित कुमार नामस्य मनीषा नामस्य रेणुका नामस्य रंजित कुमार नामस्य मनीषा नामस्य रेणुका नामस्य धीर नामस्य ध्रुव नामस्य गौतम कुमार नामस्य కట్ చేయండి వాళ్ళ తండ్రి చనిపోయిందని చెప్పి నేను కట్ చేయమని చెప్పిన సర్ అలా కట్ చేయవా పేరు చదవకైనా సర్ गौतमगोत्रस्य अनिलकुमार नामस्य सौजन्य नामस्य वेंकट नागरितेश नामस्य सहकुटुम्बानां चौरिकुलगोत्रस्य राजेन्द्रराम चुरेकर नामस्य शिवरामकृष्णप्रसादस्य बालाजी प्रसादं कलावतिनं सहकुटुम्बं धनञ्जयगोत्रस्य वीर वेंकट सत्यनारायण वर्मा नामस्य वाणी नामस्य सौजन वर्मा नामस्य लक्ष्मीश्रुतिनं श्रियान् नामस्य ऋषीणां सहकुटुम्बानां वसिष्ठगोत्रस्य वेंकट सोमराज नामस्य शिल्पा नामस्य धियानन्दस्य अर्जुनं सहकुटुम्बानां श्रीवत्सगोत्रस्य ध्यानमोहनरामस्य भावनन्दस्य साईमानसनन्दस्य भारतीनन्दस्य सहकुटुम्बानां राजनगोत्रस्य श्रीकल्याणनन्दस्य सुधारणं श्रीवैष्णवं सहकुटुम्बानां आत्रेयगोत्रस्य वेंकटगोपालकृष्णमूर्तिनन्दस्य सत्यबालनागसुन्दरनन्दस्य वेंकटसूर्यचित्रामसुब्बारनन्दस्य हरिप्रियानन्दस्य कौण्डिन्यगोत्रस्य वेंकटकृष्णमतीन्द्रनन्दस्य अंजनीविद्याकुसुमकुमारनन्दस्य विष्णुतेज कार्तिकनन्दस्य सहकुटुम्बानां पीतलगोत्रस्य राकेश नामस्य सहकुटुम्बानां वेदान्तगोत्रस्य अश्विन नितिनन्दस्य पावनी नामस्य टीकारेड्डस्य रियान सहकुटुम्बानां राजनगोत्रस्य श्रीकल्याण सुधारण श्रीवैष्णवं सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसादनन्दस्य सुब्बाराजुनन्दस्य यशवंत वेंकट साई कुमार नामस्य शामिका गौरीप्रियानन्दस्य सहकुटुम्बानां सुवर्णगोत्रस्य अग्निमित्रनामस्य श्रुतिनामस्य अर्जुननामस्य सहकुटुम्बानां ज्ञानेश्वरनामस्य रत्नमालानामस्य सहकुटुम्बानां परिकीगोत्रस्य अरुणकुमारनामस्य पवित्रानन्दस्य गुणाध्यानन्दस्य गुणवर्धनं सहकुटुम्बानां परिकीगोत्रस्य अनिलकुमारनामस्य सत्यस्वप्नानन्दस्य सुदीक्षानन्दस्य सुवंशिकानन्दस्य चन्द्रकलानन्दस्य सहकुटुम्बानां चरुकुलगोत्रस्य मोहनरेड्डनन्दस्य सुचितानन्दस्य श्रीलवणेन्द्रनन्दस्य श्रीलक्ष्मणनन्दस्य राजारेड्डनं सहकुटुम्बानां कमलगोत्रस्य रंगैगौडनन्दस्य मंगमानन्दस्य साईराम गौडनन्दस्य सहकुटुम्बानां शिवगोत्रस्य वेंकटगुरुचरण कार्तिक नामस्य मधुरमा नामस्य महालक्ष्मी सायुधृति नामस्य श्रीनिवास रावणामस्य सत्यवती नामस्य सहकुटुम्बानां कापडवटिगोत्रस्य राजयानन्दस्य अंजम्मानन्दस्य कृष्णानन्दस्य गंगामणिनन्दस्य श्रीकान्तनामस्य श्रीकान्तनामस्य मुरळीनामस्य ज्योत्स्नानं जयकुटुम्बानां अधिकामोत्रस्य
राधाकृष्णस्य ममतानन्दस्य नीलकण्ठस्य वैशालीनन्दस्य वेङ्कटरमणस्य लीलानन्दस्य सहकुटुम्बानां पशुपुलेटिवर्गस्य श्रीकान्तस्य ममतानन्दस्य श्रेयानन्दस्य मुकुन्दानन्दस्य अनुराधानन्दस्य सहकुटुम्बानां कौण्डिन्यवर्गस्य श्रीनिवासराजनन्दस्य कृष्णकुमारीनन्दस्य ऋषिकेशनन्दस्य श्रीलक्ष्मीनन्दस्य नवीनन्दस्य अभिज्ञानन्दं सहकुटुम्बानां रेचण्डवर्गस्य चन्द्रशेखररेड्डन्दस्य माधुरेनन्दस्य साईकृष्णरेड्डन्दस्य ऐकृष्णरेड्डन्दस्य वज्रमानन्दस्य सहकुटुम्बानां पादनीयवर्गस्य पुल्लयनन्दस्य हेमलतनन्दस्य सिद्धार्थ साईचन्द्रनन्दस्य सहकुटुम्बानां भार्गवीनन्दस्य चारुहास्यनन्दस्य सूर्यतेजनं सहकुटुम्बानां कौण्डिन्यवर्गस्य श्रीधरगौडनन्दस्य ललितानन्दस्य हर्षवर्धनन्दस्य परिणयनं सहकुटुम्बानां गिरिजल्लवर्गस्य प्रभाकरनन्दस्य वाणीश्रीनन्दस्य नागेश्वरनं सहकुटुम्बानां कौण्डिन्यमुनिवर्गस्य नरसिंहानन्दस्य सुमित्रानन्दस्य लक्ष्मीपतिनन्दस्य गीतानन्दस्य वेदानन्दस्य आराध्यानन्दस्य सहकुटुम्बानां मुलिगोल्लवर्गस्य दೊಡ್ಡ वेङ्कटेश्वरनन्दस्य దొడ్ల వెంకటేశ్వరనन्दस्य वेङ्कटरत्नन्दस्य रमेशनन्दस्य सहकुटुम्बानां सनातनगोत्रस्य श्रीनिवासनन्दस्य पूर्णमानन्दस्य राहुलनन्दस्य रमेशनन्दस्य सहकुटुम्बानां परिचट्टवर्गस्य वेङ्कटेश्वरनन्दस्य लक्ष्मीनन्दस्य वेङ्कटसाईचैतन्यानन्दं सहकुटुम्बानां मुराकुलगोत्रस्य विजयकुमारनन्दस्य नागराजनन्दस्य संतोषकुमारनन्दस्य धर्मनन्दस्य साईकरणन्दस्य राजेश्वरनन्दं सहकुटुम्बानां मुण्डकुलगोत्रस्य नागराजनन्दस्य कृष्णवेणनन्दस्य विनीतानन्दस्य अच्युतानन्दस्य ब्रह्मराम्बनं सहकुटुम्बानां किरीटाचलगोत्रस्य श्रीनिवासराणन्दस्य धनलक्ष्मीनन्दस्य आदित्यानन्दस्य पार्थसारदानं सहकुटुम्बानां कौण्डिन्यवर्गस्य शनैलनन्दस्य श्रीकलानन्दीरचन्द्रनन्दं सहकुटुम्बानां बेङ्गलूरुनगरस्य विजयगोपालनन्दस्य लक्ष्मीकुमारनन्दस्य शरचन्द्रनन्दस्य लास्यानन्दचन्द्रनं सहकुटुम्बानां वैष्णववर्गस्य नागभूषणनन्दनन्दस्य वीरेन्द्रनन्दस्य सुमनश्रीनन्दस्य सहकुटुम्बानां आश्रितनन्दस्य अनीशनन्दस्य आद्यानन्दस्य अयानन्दं सहकुटुम्बानां व्यवगोत्रस्य कुमारबाबुनन्दस्य कुमारबाबुनन्दस्य प्रशान्तिनन्दस्य इंद्रवेदकुमारनन्दस्य वेङ्कटरमणनन्दस्य आनन्दम्मानन्दस्य सहकुटुम्बानां संगमगोत्रस्य दुसोदनन्दस्य पद्मावतीनन्दस्य हरिप्रसादनन्दस्य मंजूरानन्दस्य गगनानन्दस्य चंद्रप्रकाशनन्दस्य जोसंप्रियानन्दस्य देवीशानन्द सहकुटुम्बानां बैडिपालगोत्रस्य अमरेन्द्ररेड्डन्दस्य लिंगारेड्डन्दस्य वसुमतीनन्दस्य विजयभास्कररेड्डन्दस्य हरिप्रियानन्दस्य तन्वीरेड्डीनन्दस्य मणिरेड्डीनन्दस्य सहकुटुम्बानां इंचट्लगोत्रस्य किरणकुमारनन्दस्य माधवनन्दस्य चिन्मयायतनन्दस्य सुभद्रनन्दस्य सहकुटुम्बानां हार्दालगोत्रस्य लिङ्गमनन्दस्य लावण्यसञ्जनस्य मणिहासनस्य सहकुटुम्बानां लिङ्गेश्वरगोत्रस्य
विवेकानंद लीलावतनाम्यस्य विक्रमनाम्यस्य पद्मनाभ मानसनाम्यस्य सहकुटुम्बं मेनलगोत्रस्य माधवनं सहकुटुम्बराजगोत्रस्य शेखरनाम्यस्य ललितनं दीक्षनं सहकुटुम्बं कपिलमानसगोत्रस्य राजेश्वरनाम्यस्य पुष्पनाम्यस्य अभिषेकनाम्यस्य श्रुतिप्रियनं सहकुटुम्बं मातृगोत्रस्य वेंकट गोपालकृष्णवर्धनसत्यवर्णनाम्यस्य वेंकटेश्वरस्तरांशवर्णनाम्यस्य लीलाहरिप्रियनं सहकुटुम्बं मार्कण्डेयगोत्रस्य श्रीनिवासनाम्यस्य मालतीनाम्यस्य लक्ष्मीनारायणं सहकुटुम्बं बसवनगोत्रस्य साईनाथनाम्यस्य माधवेन सहकुटुम्बं कलांचगोत्रस्य धर्मेन्द्रनाम्यस्य शोभानाम्यस्य हर्षद्नाम्यस्य राधिकानाम्यस्य विदेशलिपिकां सहकुटुम्बं मार्कण्डेयगोत्रस्य नितीशलिपिकां सहकुटुम्बं पैटिपालगोत्रस्य वरदकृष्णनाम्यस्य वेंकटरमणानाम्यस्य दुर्गालक्ष्मणाम्यस्य मणिकण्ठानाम्यस्य नागलक्ष्मणं सहकुटुम्बं भार्गवशूद्रस्य वंशीकृष्णनाम्यस्य ललितानां सहकुटुम्बं गायत्रीगोत्रस्य वट्टाभिरामारावनाम्यस्य बालसरस्वतीनाम्यस्य रविकुमारनाम्यस्य लक्ष्मीनाम्यस्य आदित्यारामनाम्यस्य सहकुटुम्बं रेशलगोत्रस्य नरसयनाम्यस्य ललितानाम्यस्य वरुणकुमारनाम्यस्य तरुणनाम्यस्य वन्दनानाम्यस्य सहकुटुम्बं अक्षन्द्रगोत्रस्य श्रीनिवासनाम्यस्य विद्यानाम्यस्य वरुणतेजनाम्यस्य सहकुटुम्बं चण्डेश्वरगोत्रस्य अशोकनाम्यस्य प्रेमलतानाम्यस्य राहुलनाम्यस्य राकेशनाम्यस्य सहकुटुम्बं श्यामलानाम्यस्य निर्मलाकुमारीनाम्यस्य दिवाकरनाम्यस्य अनितानां सहकुटुम्बानां बसवेश्वरगोत्रस्य रमेशकुमारनाम्यस्य सुवर्णानाम्यस्य कार्तिकनाम्यस्य सहकुटुम्बानां बसवेश्वरगोत्रस्य कृष्णनाम्यस्य निर्मलानाम्यस्य शिवानीनाम्यस्य सहकुटुम्बानां मातृगोत्रस्य आदित्यनाम्यस्य निहारिकानाम्यस्य सहकुटुम्बानां जयगोलगोत्रस्य श्रीधरनाम्यस्य विष्णुलक्ष्मणस्य सुदर्शनाम्यस्य जयश्रीनाम्यस्य सहकुटुम्बं महेन्द्रयादवनाम्यस्य कुमारानाम्यस्य नेहानाम्यस्य साईशरणाम्यस्य अनुशरणाम्यस्य कुमारस्नेहानाम्यस्य साईशरणमधुषा मलिकर्णस्य वर्धनं सहकुटुम्बं बलिगोत्रस्य आलोककुमारनाम्यस्य संगीतकुमारनाम्यस्य हिमाननं ध्रियाञ्जनं सहकुटुम्बं देवसगोत्रस्य सूर्यकुमारनाम्यस्य उषानाम्यस्य महादेवसन्देवनं सहकुटुम्बानां सन्दीपनं सहकुटुम्बानां अनादरमद्रस्य पारायण जनाबाबनाम्यस्य आनन्दनाम्यस्य सौजन्यनाम्यस्य श्रीलक्ष्मणस्य नवमिका श्रीलक्ष्मणं सहकुटुम्बानां वेदसगोत्रस्य रामकृष्णं श्रीधरलक्ष्मणस्य श्रीलक्ष्मणं धनपूरणं सहकुटुम्बानां आरेगवारंगोत्रस्य वेंकटस्वामीनाम्यस्य पद्मनाभमणिकृष्णनाम्यस्य आदित्यनाम्यस्य संयमनं जंगप्पनं सहकुटुम्बं मन्त्रेश्वरस्य रतनं राजेश्वरनं सहकुटुम्बं अक्षन्द्रगोत्रस्य नरसिंहनं सुप्रणस्य लक्ष्मीकरणं हेमन्तनाम्यस्य लक्ष्मीनं साईशरदनं सहकुटुम्बानां सनातनगोत्रस्य बालायनं जनाभावनं आनन्दं सौजन्यं दर्शनं नामकेशलक्ष्मणं सहकुटुम्बं मेडिरगोत्रस्य वेंकटनं जयदेवनाम्यस्य वन्दितानं सहकुटुम्बानां दिनेशगोत्रस्य राघवेश्वरं रमादेवनं रविकृष्णं जयादेवनं धननागसाईशनं सहकुटुम्बानां ब्रह्मचक्रवर्धस्य वेणुमाधवनाम्यस्य मोहेशान्तनाम्यस्य नित्यसाईशनं जयतसाईशनं सहकुटुम्बानां मन्त्रिगोत्रस्य श्रीनिवासनाम्यस्य इन्द्रनाम्यस्य साईकृष्णनाम्यस्य सहकुटुम्बं कासरगोत्रस्य निखिलनाथनजनं सहकुटुम्बानां बालवलगोत्रस्य महेन्द्रनं गीतानाम्यस्य निष्करटं सहकुटुम्बं रविनाम्यस्य राधिकानाम्यस्य विनाशनाम्यस्य वीरस्वामी लक्ष्मणं सहकुटुम्बं रवि शिवगोत्रस्य शंकराचार्यस्य शरदनं शंकरनं वर्धनं शिवानन्दं सहकुटुम्बं पुण्यकरगोत्रस्य वेंकटनारायणस्य
सत्यसावित्रीनन्दस्य श्रीनिवासनन्दस्य मोहिनीनन्दस्य सहगुणमानं बैडिपालगोत्रस्य कोटवीरवेङ्कटेश्वरानन्दस्य कोटवीरवेङ्कटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य साई दुर्गाप्रसादनन्दस्य वेङ्कटतेजानन्द सहकुटुम्बानां नागेश्वरगोत्रस्य श्रीनिवासनन्दस्य स्वातिनन्दस्य राणीनन्दस्य ऋषिकानन्दस्य ऋषिकानन्द सहकुटुम्बानां सत्यकर्मऋषिगोत्रस्य सत्यकर्मऋषिगोत्रस्य भानुप्रकाशनन्दस्य नागरेखानन्दस्य योगानन्दस्य पाण्डुनन्दस्य भाग्यमानन्दस्य सहकुटुम्बं नक्षत्रगोत्रस्य दीक्षपतिनन्दस्य सत्यमानन्दस्य श्यामकुमारनन्दस्य साईकुमारनन्दस्य स्वातिनन्दस्य सहकुटुम्बानां गार्गीगोत्रस्य श्रीनिवासनन्दस्य वसन्तनन्दस्य गीतानन्दस्य नितिनसाईनन्दस्य सहकुटुम्बानां पशुपतिगोत्रस्य नरसिंहरावनन्दस्य लतेश्वरीनन्दस्य नागश्रीनन्दस्य सूर्यश्रीनन्द सहकुटुम्बानां औद्गल्यगोत्रस्य शेषगिरिराजोदनं भामतनं सहकुटुम्बानां भारतगोत्रस्य सुनीलनन्दस्य माधुरीनन्दस्य अभियानशरणं सहकुटुम्बानां मधुनगोत्रस्य हरीशरेड्डिनन्दस्य सर्वन्तिनन्दस्य मन्वितरेड्डन् सहकुटुम्बानां अक्षिणगोत्रस्य नवीनकुमारनन्दस्य सत्यानन्द सहकुटुम्बानां रेचलगोत्रस्य श्रीनिवासनन्दस्य लक्ष्मीनन्दस्य निकितानन्दस्य सहकुटुम्बानां कपिसारगोत्रस्य चन्द्रशेखरनन्दस्य सुभाषनन्दस्य सुजश्रीनन्दस्य श्रीघनानन्द सहकुटुम्बानां शेखरगोत्रस्य वेङ्कट स्वप्नानन्दस्य कार्तिकनन्द सहकुटुम्बानां सुवर्णसुगोत्रस्य शिवनागेश्वरनन्दस्य इन्द्राणीनन्दस्य ज्ञानसिद्धनन्दस्य भास्करम्मानं सहकुटुम्बानां पगडिबालगोत्रस्य दुर्गं चामुण्डेश्वरीनन्दस्य नञ्जिकट्टनन्दस्य लहरीनन्दस्य नन्दिनीनन्दस्य आश्रितनन्दस्य अजयनन्द सहकुटुम्बानां धनञ्जयगोत्रस्य रामसोमेश्वरनन्दस्य नव्यशेवर्णं सत्यसाईनन्दस्य आश्रितश्री शिवश्रावणं सहकुटुम्बानां मारण्यगोत्रस्य वीरवेङ्कटसत्यनारायणनन्दस्य सुनीतानन्दस्य गौतमनन्दस्य वेदान्तस्य पोचम्मानं सहकुटुम्बानां वरल्यगोत्रस्य श्रीनिवासनन्दस्य साहित्यनन्दस्य प्रणवनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य वीरवेङ्कटवरप्रसादनन्दस्य नागजगदीश्वरनन्दस्य लावण्यनन्दस्य सत्यवतीनन्दस्य सहकुटुम्बानां गार्गीगोत्रस्य रामारावनन्दस्य उमावतीनन्दस्य सुरेशनन्दस्य अर्चनानन्दस्य हरीशनन्दस्य स्वातिनन्दस्य मनस्विनन्दस्य हिरण्यनन्दस्य श्रीनिधिनन्दस्य दिनेशं सहकुटुम्बानां पद्मगोत्रस्य अरुणकुमारनन्दस्य हारिकानन्दस्य सरोजिनीदेवनं सहकुटुम्बानां वरलक्ष्मीगोत्रस्य गङ्गाधररावनन्दस्य माधवी वसन्तकुमारनन्दस्य देवी संयुक्तानां सहकुटुम्बानां कौण्डिन्यमहारिगोत्रस्य अमरनन्दस्य नीलिमानन्दस्य प्रत्यनरजितग्नं सहकुटुम्बानां काशीगोत्रस्य लक्ष्मीकुमारनन्दस्य
सतीशं दुर्गार्जुनं दहकुडं तमद्रवदस्य बालराजनाम्यस्य रैतनाम्यस्य अक्षितान्तगायत्राणं दहकुडं मानं मार्कण्डेयगोत्रस्य महेश्वरनाम्यस्य श्रीलतानाम्यस्य अक्षितानाम्यस्य गायत्राणं दहकुडं मानं मार्कण्डेयगोत्रस्य महेश्वरनाम्यस्य श्रीलतानाम्यस्य रोहितं दहकुडं मानं बसवगोत्रस्य कृष्णनाम्यस्य स्वरूपानाम्यस्य मनोप्रियनाम्यस्य स्वप्नानाम्यस्य नागेन्द्रनाम्यस्य हयवर्धनं दहकुडं मानं हयवर्धनं दहकुडं मानं वसुरभद्रस्य विश्रानाम्यस्य स्वरूपानाम्यस्य मनोप्रियनाम्यस्य स्वप्नानाम्यस्य नागेन्द्रनाम्यस्य रतनकुमारं दहकुडं मानं चिरकुमारगोत्रस्य वेंकटरेड्डन्यस्य वरदनाम्यस्य विनयरेड्डन्यस्य विकासरेड्डन्यस्य निखिलानंद दहकुडं मानं वरदजयगोत्रस्य हरिनाथनाम्यस्य परमेश्वरनाम्यस्य वेंकटहरितनाम्यस्य लोहितश्री वेंकटहरानंद दहकुडं मानं मंजिलगोत्रस्य नरसिंहनाम्यस्य नवीननाम्यस्य विजयकुमारनाम्यस्य हेमन्तकुमारनाम्यस्य शंकरनाम्यस्य पद्मनाम्यस्य अभिनाम्यस्य सहकुडं मानं कौण्डिन्यवर्धस्य पल्लवीनाम्यस्य षण्मुखनाम्यस्य शब्दरत्नाम्यस्य वासवनाम्यस्य दुर्गाललितनाम्यस्य अतीशनाम्यस्य विक्रेतनाम्यस्य सर्वाणीनाम्यस्य हरदशनाम्यस्य हरियाणं दहकुडं मानं कौण्डिन्यवर्धस्य प्रतापनाम्यस्य रुक्मिणीनाम्यस्य शरणाम्यस्य रम्यानाम्यस्य दुर्वेदनाम्यस्य वेदव्रतनाम्यस्य दहकुडं शिवगोत्रस्य गंगाधरनाम्यस्य माधवीनाम्यस्य साईश्रीनां दहकुडं मानं गोविन्दगोत्रस्य पारिजातनाम्यस्य वेंकटेशनाम्यस्य मंजुलानाम्यस्य लक्ष्मी प्रसन्नं दहकुडं मानं यक्षमार्गस्य सत्यनारायणाम्यस्य उमादेवीनाम्यस्य वरुणकुमारनाम्यस्य दिव्यानाम्यस्य युवानाम्यस्य आद्यानं दहकुडं मानं कण्डमहर्षवदस्य प्रकाशनाम्यस्य चन्द्रकलानाम्यस्य विष्णुवर्धनाम्यस्य लक्ष्मीनाम्यस्य सहस्रानं दहकुडं मानं सौरगोत्रस्य रमेन्द्रनाम्यस्य कुमारानाम्यस्य गजाननाम्यस्य शिवानन्दनं दहकुडं मानं महेन्द्रवर्धस्य विक्षुवदनाम्यस्य सत्यम्मनाम्यस्य सत्य श्यामकुमारनाम्यस्य साईकुमारनाम्यस्य स्वादिनां दहकुडं मानं श्री भगवताग्नेय भगवद्गीतार्थं प्रातःसन्ध्या रुद्राभिषेकं रुद्रहोमान् यहोष्ये